अभिवादये अहमस्मि नारायण दत्तमिश्रः अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे आदौ प्रमुखाः वार्ताः। संसदः प्रावृट् सत्रस्य अद्य अस्ति अन्तिमं दिनं। लोकसभायां निजसदस्यानां प्रस्तावेषु भवेत् चर्चा। ह्यः पारितं गतं खनन खनिज सम्बद्धं विधेयकम्। राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या अद्य 15,000-संख्याकेभ्यः कलाकारेभ्यः प्रदद्यात् संगीत नाटक अकादमी पुरस्कारम्। अकादम्याः एष पुरस्कारः उत्कृष्टतायाः अथ उपलब्धेः सर्वोच्चमानकस्य अस्ति प्रतीकभूतः। झारखंड राज्ये छात्राणां विरोधप्रदर्शनं सततं जायमानम्। देवेन्द्र महतो इत्यसौ पुनरपि आन्दोलनस्थले प्रत्यागमनस्य प्रकटितवान् स्वीयाम् इच्छां। प्रतिकूल स्वास्थ्यकारणात् असौ रांची चिकित्सालये आसीत् प्रविष्टः। कोलंबिया देशे अनुभूतेन भूकम्पेन मृतकानां संख्या 200 यावत् संवर्धिता। साहाय्योद्धारकार्याणि सन्ति तत्र जायमानानि। नैकेषां जनानाम् अन्वेषणार्थं साहाय्योद्धारदलानि सन्ति तत्र संलग्नानि। अथ भारतीयं क्रिकेट् दलं सेप्टेम्बर् मासे क्रीडेत् अफगानिस्तान दलविरुद्धं 20-20 स्पर्धात्रयम्। सेप्टेम्बर् मासस्य 13 दिनाङ्कात् 17 दिनाङ्कं यावत् क्रीडिताः भवेयुः एताः स्पर्धाः। दिल्ल्याः अरुण जेटली प्राङ्गणे भवेयुः एताः स्पर्धाः। साम्प्रतं वार्ताः विस्तृतीकृताः। संसदः प्रावृट् सत्रस्य अद्य अन्तिमं दिनम् अस्ति। लोकसभायां निजसदस्यानां प्रस्तावेषु तावत् अद्य चर्चा भवेत् इति समाकल्यमानमस्ति। ह्यः पारितं तावत् अभवत् खनन खनिज सम्बद्धं महत्त्वपूर्णं विधेयकम्। राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या अद्य गतवर्षद्वयार्थं 15,000-संख्याकेभ्यः कलाकारेभ्यः संगीतनाटक अकादम्याः छात्रवृत्तिः अथ पुरस्कारान् प्रदद्यात्। नवदिल्लीस्थिते विज्ञानभवने आयोज्यमाने एतस्मिन् पुरस्कार समारोहे संस्कृति पर्यटन मंत्री गजेन्द्र सिंह शेखावतः अथ संस्कृति राज्यमंत्री राव इंद्रजीत सिंह इत्यसौ अपि उपस्थितो भवेताम्। अवधातव्यमस्ति यत् देशस्य विभिन्न राज्येभ्यः अथ केन्द्रशासितप्रदेशेभ्यः चिताः एते कलाकाराः वस्तुतः सम्पूर्णदेशस्य प्रतिनिधित्वं कुर्वन्ति। झारखण्डे छात्राणाम् आन्दोलनं 20तमे अपि दिने निरन्तरं प्रवर्तमानमस्ति। छात्राः जयपाल सिंह मुंडा क्रीडाङ्गणे स्वीयाग्रहं प्रकटयन्तः विरोधप्रदर्शने स्थिताः सन्ति। यावत् स्वीयाग्रहपरेषु विषयेषु समाधानं न अवाप्तं स्यात् तावत् आन्दोलनम् अस्माकं निरन्तरं प्रचलिष्यति इति विरोधान्दोलनरताः छात्राः अभिप्रयन्ति। छात्राः जेपीएससी जेएसएससी इत्येतत् सम्बद्धस्य परीक्षायाः प्रागेव प्रश्नपत्रप्रकटीकरणविषयस्य अन्वीक्षणं, नियुक्तिप्रक्रियायां पारदर्शिताम् अथ लम्बितनियुक्तीनां शीघ्रसम्पादनं च अध्यर्थयन्तः सन्ति। प्रदर्शनकारिणः छात्राः एते सोरेन-प्रशासनम् अभिलक्ष्य आश्वासनस्य याचनामपि कुर्वन्तः सन्ति। सहैव तैः कथितानाम् अनियमिततानां सीबीआई इत्येतेन अभिकरणेन अन्वेषणस्य प्रबलः आग्रहः अपि क्रियमाणः अस्ति। रांचीनगर्यां प्रदर्शनकारिषु छात्रेषु आरक्षिभिः विहितस्य दण्डप्रहरणस्य विषयम् आश्रित्य तावत् राजनीतिप्रपञ्चः अपि तीव्रतरः जातः अस्ति। रांचीनगरतः सांसदः अथ रक्षा राज्यमन्त्री संजय सेठ इत्यसौ राज्यप्रशासनं लक्ष्यीकृतवान्। असौ अवदत् यत् स्वभविष्यस्य विषये स्वरम् उत्थापयद्भिः छात्रैः सह संवादस्य स्थाने राज्यप्रशासनम् आरक्षिबलप्रयोगं करोति इति नूनं धिगास्पदम्। संजय सेठ इत्यसौ कांग्रेस दलमपि भर्त्सयन् आरोपितवान् यत् जेपीएससी जेएसएससी इत्यनयोः परीक्षयोः कथितानां तावत् 400 कोटिरूप्यकाणाम् उत्कोचादिभ्रष्टाचाराणाम् अन्वीक्षणं परिहर्तुं सोरेन प्रशासनं साहाय्यं करोति इति। TDPL
के द्वारा, चाहे जेपीएससी हो चाहे जेएसएससी हो, ये 400 घोटाला करोड़ का घोटाला हुआ। ये हिस्सेदारी किसको गई? छात्र इसीलिए पूछ रहे हैं सीबीआई जांच क्यों नहीं दे रहे? क्यों? क्योंकि मुख्यमंत्री के अगल बगल के लोग, कांग्रेस पार्टी के बड़े बड़े नेताओं के लोग उस नेट में फंसे हुए हैं। सरकार खतरे में पड़ जाएगी। किंतु झारखंड के बच्चे अडिग हैं, वो धरना जारी रखेंगे। संसदीय विशिष्टान्वीक्षण समितिः इलाहाबादोच्च न्यायालयस्य पूर्वन्यायमूर्तिं यशवंत वर्मा इत्येतं तदीय शासकीय आवासे धनराशिप्राप्तेः प्रकरणे साक्षात् दोषिणं निर्धारितवती। एतस्याः समितेः प्रतिवेदनानुसारं तस्य शासकीय आवासस्य भण्डारकक्षे अर्धदग्धानां मुद्रापत्राणां महती उपलब्धिः जाता आसीत्। वस्तुतः न्यायमूर्तिः वर्मा एतद् धनराशेः स्रोतः स्वामित्वं च इत्येतयोः विषययोः सन्तोषजनकं स्पष्टीकरणं दातुं न समर्थः अभवत्। प्रकरणमेतद् गतवर्षस्य मार्च मासे तस्य आवासे अग्निकाण्डस्य अनन्तरं प्रकाशम् आयातमासीत्। प्रधानमंत्री नरेंद्र मोदी पूर्व राष्ट्रपतेः रामनाथ कोविंदवर्यस्य ट्रायम्फ ऑफ द इंडियन रिपब्लिक माई लाइफ माई स्ट्रगल्स इति शीर्षकसमन्वितस्य पुस्तकस्य विमोचनं कृतवान्। एतस्मिन् पुस्तके रामनाथ कोविंदवर्यस्य जीवनयात्रायाः, तत्र नाम तस्य अनुभवानां, संघर्षाणां, सार्वजनिकजीवनस्य सफलतानां च उल्लेखः निहितः अस्ति। रामनाथ कोविंदवर्यस्य जीवनं प्रधानमन्त्रिणा प्रेरणास्रोतस्त्वेन प्रतिपादितम्। असौ एतस्मिन् विषये निरूपितवान् यत् कोविंदवर्यः जीवनगतेषु संघर्षेषु कष्टेषु च मूल्यानि दायित्वानि च दृढरीत्या निर्व्यूढवान्। तस्य जीवनं नूनं भारतीयस्य लोकतन्त्रस्य किं वा गणतन्त्रस्य विजयस्वरूपमस्ति इति प्रधानमन्त्रिणा अभिहितम्। मैंने उनके जीवन को जितना समझा है, उनकी कार्यक्षमताओं को जितना जाना है, मैं पूरे विश्वास से कह सकता हूं कि श्री रामनाथ कोविंद जी की ऑटोबायोग्राफी अपने आप में भारतीय लोकतंत्र और भारतीय समाज के लिए एक धरोहर बनेगी। कोविंदवर्यस्य जीवनं युवजनेभ्यः प्रेरणादायकमस्ति। प्रधानमन्त्री प्रोक्तवान् यत् कोविंदवर्यः कदापि संसाधनानाम् अभावेन बाधितः न अभवत्। विकसितभारतस्य आत्मनिर्भरभारतस्य च कृते भविष्ये कोविंदवर्यसदृशस्य युववर्गस्य एव आवश्यकता अस्ति। हमें भविष्य में कोविंद जी जैसे अनेकों युवा चाहिए, जो परेशानियों से परास्त न हो, जो मुश्किलों से मायूस न हो, बल्कि अपनी मेहनत से हर मंजिल को आसान बनाने का हौसला रखे। इसी बदलाव से सशक्त भारत के निर्माण का संकल्प पूरा होगा। यहीं से आत्मनिर्भर और विकसित भारत का रास्ता बनेगा। प्रधानमन्त्रिणा प्रोक्तं यत् कठिनसमयः जीवनस्य मूल्यानि प्रकाशयति। समाजस्य राष्ट्रस्य च सेवार्थं तद्वारा प्रेरणा अवाप्यते इत्यपि तेन उक्तम्। प्रधानमन्त्रिणा सहैव निगदितं यत् जीवने सफलतार्थं वस्तुतः कथमपि लघुमार्गः न भवति इति। भारतस्य वाणिज्योद्यमिता संवर्धनदिशि नवदिल्ल्याः भारतमण्डपम् इत्याख्ये स्थाने ऐषमः भारतीयव्यापारमहोत्सवस्य भव्यः समारम्भः अभवत्। चतुर्दिवसात्मके एतस्मिन् महोत्सवे सूक्ष्म लघुमध्यमोद्यम नवाचार विनिर्माण निर्यातकेभ्यः स्थानप्रदानमिति लक्ष्यमस्ति। केन्द्रीय वाणिज्योद्योगमन्त्री पीयूष गोयलः एतस्मिन् अवसरे निरूपितवान् यत् मुक्तव्यापारसहभागितायाः माध्यमेन भारतीयसमवायिभ्यः बृहत्तमानां वैश्विकापणानां द्वाराणि उद्घाटितानि सन्ति। अपरत्र केन्द्रीय वाणिज्योद्योग राज्यमन्त्री जितेन प्रसादः अपि कथितवान् यत् विकसितदेशैः समं जातेन सन्धिना भारतस्य वैश्विकवाणिज्यपरं साधितं लक्ष्यम् इतोपि दृढतरम् अभवत् इति।
राष्ट्रभक्तेः राष्ट्रियैकतायाः च सन्देशेन साकं नवदिल्ल्याः कर्तव्यपथे भव्यायाः त्रिवर्णध्वजयात्रायाः आयोजनम् अभवत्। हर घर तिरंगा हर मन तिरंगा इत्येतेन सन्देशेन समम् आयोजितायाम् एतस्यां यात्रायां बहुसंख्याकाः युवकाः हस्ते त्रिवर्णध्वजम् उत्थाय भागम् अगृह्णन्। यात्रायाः नेतृत्वं तावत् भाजपा इत्येतस्य दलस्य राष्ट्रीयाध्यक्षः अथ सांसदः नितिन नबीनः अकरोत्। एतस्मिन् अवसरे केन्द्रीय स्वास्थ्य राज्यमन्त्री हर्ष मल्होत्राः, दिल्ल्याः मुख्यमन्त्रिपदासीनः रेखा गुप्ता, दिल्ली प्रशासनस्य अनेके मन्त्रिणः च उपस्थिताः अभवन्। दिल्ल्याः मुख्यमन्त्रिपदासीना रेखा गुप्ता अपि यात्रायाम् एतस्यां राष्ट्रियैकतायाः देशभक्तेः च भावनायाः सहभागपुरस्सरं संवर्धनं विहितवती। तावत् त्रिवर्णध्वजयात्रायाः क्रमे भाजपा इत्येतस्य दलस्य अध्यक्षः नितिन नबीनः अवदत् यत् देशस्य गौरवप्रतीकभूतः त्रिवर्णध्वजः एषः एकैकस्य भारतीयस्य हृदये देशभक्तिभावं सुदृढं करोति इति। सम्पूर्णे हि देशे 80तमं स्वतन्त्रतादिवसम् अभिलक्ष्य सज्जताः तीव्रतराः जाताः सन्ति। तावत् प्रसारभारती रक्तदुर्गे स्वतन्त्रतादिवसस्य प्रत्यक्षप्रसारणार्थं सर्वविधं कार्यं निष्पादयति। सूचनाप्रसारणमन्त्रालयसचिवः चञ्चलकुमारः अथ प्रसारभारत्याः मुख्यकार्यपालकाधिकारी गौरव द्विवेदी अन्ये च वरिष्ठाधिकारिणः एतत् प्रसारणस्य सज्जतां समीक्षितुं रक्तदुर्गं प्राप्तवन्तः। एतस्मिन् अवसरे सूचनाप्रसारणमन्त्रालयसचिवः चञ्चलकुमारः अवदत् यत् जनानाम् अनुभवस्य गुणवत्तावर्धनार्थं नूतनाः प्रविधयः अस्माभिः समुपयुज्यमानाः सन्ति इति। सूचना प्रसारण मंत्रालय द्वारा जो 15 अगस्त पर माननीय प्रधानमंत्री जी का कार्यक्रम होता है, वो जो संबोधन करते हैं देश को, उसके लिए सारी व्यवस्था जो हम लोग कर रहे हैं उसका हमने जायजा लिया। हम लोगों ने प्रयास किया है कि पहले से ज़्यादा अच्छी तरीके से हम लोग पूरे कार्यक्रम को लोगों के सामने ले जाएं। देश विदेश और यहाँ सामने जो बैठी जनता है वो अच्छे से माननीय प्रधानमंत्री जी के भाषण को सुन सके, उनकी बातों को सुन सके। इसकी हम लोगों ने अच्छी व्यवस्था की है आकाशवाणी पर, दूरदर्शन पर। साथ ही देश विदेश के अन्य चैनल भी अगर चाहे तो हमारी फीड को ले सकते हैं, उसे दूर दराज के क्षेत्रों में भी पहुंचा सकते हैं। उन्होंने व्यवस्था की है कि लेटेस्ट टेक्नोलॉजी के साथ हम लोग सारी बातों को करें और इसके लिए पूरी तैयारी कर ली है। भारतीय क्रिकेट दलं सेप्टेम्बर मासे अफगानिस्तान दलविरुद्धं 20-20 स्पर्धात्रयं क्रीडितुं सन्नद्धं भवेत्। सेप्टेम्बर मासस्य 13 दिनाङ्कात् 17 दिनाङ्कं यावत् एताः सर्वाः अपि स्पर्धाः क्रीडिता भवेयुः। दिल्ल्याः अरुण जेटली क्रिकेट प्राङ्गणे तावत् एताः समाः अपि स्पर्धाः स्युः। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।